क्ति कन्यकु श्रीमहालक्ष्मीकिनी नीरजालयमुनकु नीराजनं नीराजनम् नीराजनम् क्षीराक्थि महा। क्षि मोमुनको जक्कव बुलको जल जाक्षि मोमुनको जचम् बुलको ओम प्रकृत्यै नमः ओम विकृत्यै नमः ॐ विद्याय नमः सर्वभूतहितप्रदायै नमः श्रद्धायै नमः ॐ विभूत्यै नमः सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाचे नमः ॐ पद्मालयायै नमः ॐ पद्मायै नमः ॐ शुचये नमः ॐ स्वाहायै नमः ॐ स्वधायै नमः ॐ सुधायै नमः ॐ धन्यायै नमः ॐ हिरण्मयै नमः ॐ लक्ष्म्यै नमः ॐ नित्यपुष्टायै नमः ॐ विभावर्यै नमः ॐ आदित्यै नमः ॐ दै नमः ॐ दीप्तायै नमः वसुधायै नमः ॐ वसुधारिण्यै नमः ॐ कमलायै नमः ॐ कन्तायै नमः ॐ क्षमायै नमः ॐ क्षीरोदसम्भवायै नमः ॐ अनुग्रहपराय नमः ॐ वृद्धय नमः ॐ अनघायै नमः ॐ हरिवल्लभायै नमः ॐ अशोकायै नमः ॐ अमृतायै नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणाय नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियायै नमः ॐ पद्महस्तायै नमः ॐ पद्माक्ष्यै नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुख्यै नमः ॐ पद्मनाभप्रियायै नमः ॐ रमायै नमः ॐ पद्ममालाधरायै नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पुण्यगन्धाय नमः ॐ सुप्रसन्नायै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहर्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपायै नमः ॐ इन्दिराय नमः ॐ इन्दुशीतलायै नमः ॐ आह्लादजनन्यै नमः ॐ पुष्ट्यै नमः ॐ शिवायै नमः ॐ शिवकर्त्यै नमः ॐ सत्यै नमः ॐ विमलाय नमः ॐ विश्वजनन्यै नमः ॐ पुष्टये नमः दारिद्रनाशिन्यै नमः ॐ प्रीतिपुष्करिण्ये नमः ॐ शान्तायै नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ श्रियै नमः ॐ भास्कर्यै नमः ॐ बिल्वनिलयायै नमः ॐ वरारोहायै नमः यशस्विन्यै नमः ॐ वसुन्धरायै नमः ॐ उदाराङ्गायै नमः ॐ हरिण्ये नमः ॐ हेममालिन्ये नमः ॐ धनधान्यकर्यै नमः ॐ सिद्धये नमः ॐ त्रैनसौम्यायै नमः ॐ शुभप्रदायै नमः ॐ नृपवेष्मगतानन्दायै नमः ॐ वरलक्ष्मी नमः ॐ वसुप्रदायै नमः ॐ शुभायै नमः ॐ हिरण्यप्राकारायै नमः ॐ समुद्रतनयायै नमः ॐ जयायै नमः ॐ मङ्गलदेव्यै नमः ॐ विष्णुवक्षस्थल नमः ॐ स्थितायै नमः ॐ विष्णुपत्यै नमः ॐ प्रसन्नाक्ष्यै नमः ॐ नारायणसमाश्रितायै नमः दारिद्रध्वंसिन्यै नमः ॐ देव्यै नमः ॐ सर्वोपद्रववारिण्ये नमः ॐ नवदुर्गायै नमः ॐ महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः लज्ञानसम्पन्नायै नमः ॐ भुवनेश्वर्यै नमः इति श्रीलक्ष्मीष्टोत्तरशतनामावलि समाप्तम्